नमो नमः। अहम् अधुना एकं श्लोकं प्रस्तौमि, यः आत्मनः श्रेयचिन्तनविषये प्रेरणां प्रयच्छति। श्लोकः ईदृशः: य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च, न कुर्यात् अहितं कर्म स परेभ्यो कदापि च। अत्र एवं कथितमस्ति यत् यः आत्मनः श्रेयः इच्छति, यः पुरुषः या स्त्री वा आत्मनः कल्याणम् इच्छति, प्रभूतानि सुखानि अपि इच्छति, अर्थात् आत्मनः सुखम् इच्छति, आत्मनः कल्याणम् इच्छति, स अपरेषाम् अहितं कर्तुम् अन्यजनानाम् अहितं कार्यं कर्तुं न समर्थः भवेत्। अत्र इदमपि ध्वनितं भवति, आत्मनः कल्याणं कुर्वतः जनस्य अन्येषाम् एवं शत्रूणामपि अहितं कर्तुं समयं न प्राप्नोति इति भावः। अर्थात् यदा कश्चित् आत्मनः कल्याणस्य विषये, श्रेयस्य विषये चिन्तनं करोति, तदा तस्य मनः सर्वदा हिते एव प्रवर्तते, हितचिन्तयाः अन्तः न भवति। यदा मधुमक्षिका स्वकीये कोशे, आत्मनिर्मितेषु कोशेषु निरन्तरमधुसङ्ग्रहे मधुसंस्कारकर्मणि अपि व्यस्तः भवति, प्रवृत्तः भवति, तथैव आत्मकल्याणम् इच्छतः जनस्य अवस्था तादृशी भवति। स आत्मनः चिन्तयाः विषये तादृशः मग्नः लग्नः भवति, स समयं न प्राप्नोति अन्यत् सर्वं चिन्तयितुं, यतोहि हितचिन्तयाः अन्तो नास्ति, कल्याणचिन्तयाः अन्तो नास्ति, तेन आत्मा पवित्रः भवति। एतादृशः पवित्रात्मा अपरेषाम् अहितं चिन्तयितुं न शक्नोति। स जानाति यत् कर्म आत्मनः कृते अहितं भवति, तत् कर्म अन्येषां कृते किमर्थं करणीयमस्ति। अतः आत्महितरतस्य जनस्य बुद्धिः संस्कृता पवित्रा वर्तते, स अन्यस्य कदापि अहितं न करोति, न चिन्तयति, करोति इति तस्य शब्दस्य अवसरः न भवति, स कदापि चिन्तनं न करोति, यः कदापि चिन्तनं न करोति स कार्ये कथम् अहितं करिष्यति। अर्थात् सत्चिन्तारतस्य जनस्य मनः सत्चिन्तायां रमते,
पवित्रकर्मसु रमते स कदापि अहितं कार्यं न करोति. यत् कार्यम् आत्मनः कृते दुःखदायकं भवति एतत् जानाति. सः कथं तादृशं कर्म शत्रूणां कृते परेषां कृते करिष्यति. अतः अस्मात् श्लोकात् इयं शिक्षा प्राप्यते यत् आत्मकल्याणकर्मसु वयं सर्वे लग्नाः मग्नाः भविष्यामः. अनेन अन्येषाम् अहितं चिन्तयितुम् अवसरः न आयाति. अतः येषु कर्मसु अस्माकं हितं निहितमस्ति, आत्मनः कल्याणं, समाजस्य परिवारस्य कल्याणं, समाजस्य कल्याणं, राष्ट्रस्य कल्याणं निहितमस्ति, तत् कर्म एव करणीयं, न तु अन्यत्. अतः सम्यक्तया कथितमस्ति, य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यात् अहितं कर्म सपरेभ्यः कदापि च. नमो नमः.